अथ श्रीगणनायकाष्टकम्। एकदन्तं महाकायं तप्तकाञ्चनसन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम्। मौञ्जीकृष्णाजिनधरं नागयज्ञोपवीतिनं बालेन्दुबिलसन्मौलिं वन्देऽहं गणनायकम्। अम्बिकाहृदयानन्दं मातृभिः परिपालितं भक्तप्रियं मदोन्नमतं वन्देऽहं गणनायकम्। चित्ररत्नविचित्राङ्गं चित्रमालाविभूषितं चित्ररूपधरं देवं वन्देऽहं गणनायकम्। गजवक्त्रं सुरश्रेष्ठं कर्णचामरभूषितं पाशाङ्कुशधरं देवं वन्देऽहं गणनायकम्। मूषिकोत्तममारुह्य देवासुरमहाहवे योद्धुकामं महावीर्यं वन्देऽहं गणनायकम्। यक्षकिन्नरगन्धर्वा सिद्धविद्याधरे सदा स्तूयमानं महात्मानं वन्देऽहं गणनायकम्। सर्वविघ्नकरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकम्। गणाष्टकमिदं पुण्यं भक्तितो यः पठेन्नरः विमुक्तः सर्वपापेभ्यो रुद्रलोकं स गच्छति। एकदन्तं महाकायं तप्तकाञ्चनसन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम्। मौञ्जीकृष्णाजिनधरं नागयज्ञोपवीतिनं बालेन्दुबिलसन्मौलिं वन्देऽहं गणनायकम्। अम्बिकाहृदयानन्दं मातृभिः परिपालितं भक्तप्रियं मदोन्नमतं वन्देऽहं गणनायकम्। चित्ररत्नविचित्राङ्गं चित्रमालाविभूषितं चित्ररूपधरं देवं वन्देऽहं गणनायकम्। गजवक्त्रं सुरश्रेष्ठं कर्णचामरभूषितं पाशाङ्कुशधरं देवं वन्देऽहं गणनायकम्। मूषिकोत्तममारुह्य देवासुरमहाहवे योद्धुकामं महावीर्यं वन्देऽहं गणनायकम्। यक्षकिन्नरगन्धर्वा सिद्धविद्याधरे सदा स्तूयमानं महात्मानं वन्देऽहं गणनायकम्। सर्वविघ्नकरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकम्। गणाष्टकमिदं पुण्यं भक्तितो यः पठेन्नरः विमुक्तः सर्वपापेभ्यो रुद्रलोकं स गच्छति। एकदन्तं महाकायं तप्तकाञ्चनसन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम्। मौञ्जीकृष्णाजिनधरं नागयज्ञोपवीतिनं बालेन्दुबिलसन्मौलिं वन्देऽहं गणनायकम्। अम्बिकाहृदयानन्दं मातृभिः परिपालितं भक्तप्रियं मदोन्नमतं वन्देऽहं गणनायकम्।
चित्ररत्नविचित्राङ्गं चित्रमालाविभूषितं चित्ररूपधरं देवं वन्देऽहं गणनायकं गजवक्त्रं सुरश्रेष्ठं कर्णचामरभूषितं पाशाङ्कुशधरं देवं वन्देऽहं गणनायकं मूषिकोत्तममारुह्य देवासुरमहाहवे योद्धुकामं महावीर्यं वन्देऽहं गणनायकं यक्षकिन्नरगन्धर्वा सिद्धविद्याधरे सदा स्तूयमानं महात्मानं वन्देऽहं गणनायकं सर्वविघ्नकरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकं गणाष्टकमिदं पुण्यं भक्तितो यः पठेन्नरः विमुक्तः सर्वपापेभ्यो रुद्रलोकं स गच्छति एकदन्तं महाकायं तप्तकाञ्चनसन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकं मौञ्जीकृष्णाजिनधरं नागयज्ञोपवीतिनं बालेन्दुबिलसन्मौलिं वन्देऽहं गणनायकम् अम्बिकाहृदयानन्दं मातृभिः परिपालितं भक्तप्रियं मदोन्नमतं वन्देऽहं गणनायकं चित्ररत्नविचित्राङ्गं चित्रमालाविभूषितं चित्ररूपधरं देवं वन्देऽहं गणनायकं गजवक्त्रं सुरश्रेष्ठं कर्णचामरभूषितं पाशाङ्कुशधरं देवं वन्देऽहं गणनायकं मूषिकोत्तममारुह्य देवासुरमहाहवे योद्धुकामं महावीर्यं वन्देऽहं गणनायकं यक्षकिन्नरगन्धर्वा सिद्धविद्याधरे सदा स्तूयमानं महात्मानं वन्देऽहं गणनायकं सर्वविघ्नकरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकं गणाष्टकमिदं पुण्यं भक्तितो यः पठेन्नरः विमुक्तः सर्वपापेभ्यो रुद्रलोकं स गच्छति एकदन्तं महाकायं तप्तकाञ्चनसन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकं मौञ्जीकृष्णाजिनधरं नागयज्ञोपवीतिनं बालेन्दुबिलसन्मौलिं वन्देऽहं गणनायकम् अम्बिकाहृदयानन्दं मातृभिः परिपालितं भक्तप्रियं मदोन्नमतं वन्देऽहं गणनायकं चित्ररत्नविचित्राङ्गं चित्रमालाविभूषितं चित्ररूपधरं देवं वन्देऽहं गणनायकं गजवक्त्रं सुरश्रेष्ठं कर्णचामरभूषितं पाशाङ्कुशधरं देवं वन्देऽहं गणनायकं मूषिकोत्तममारुह्य देवासुरमहाहवे योद्धुकामं महावीर्यं वन्देऽहं गणनायकं यक्षकिन्नरगन्धर्वा सिद्धविद्याधरे सदा
स्तूयमानं महात्मानं वन्देऽहं गणनायकं सर्वविघ्नकरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकं गणाष्टकमिदं पुण्यं भक्तितो यः पठेन्नरः विमुक्तः सर्वपापेभ्यो रुद्रलोकं स गच्छति। एकदन्तं महाकायं तप्तकाञ्चनसन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकं मौञ्जीकृष्णाजिनधरं नागयज्ञोपवीतिनं बालेन्दुबिलसन्मौलिं वन्देऽहं गणनायकम् अम्बिकाहृदयानन्दं मातृभिः परिपालितं भक्तप्रियं मदोन्नमतं वन्देऽहं गणनायकं चित्ररत्नविचित्राङ्गं चित्रमालाविभूषितं चित्ररूपधरं देवं वन्देऽहं गणनायकं गजवक्त्रं सुरश्रेष्ठं कर्णचामरभूषितं पाशाङ्कुशधरं देवं वन्देऽहं गणनायकं मूषिकोत्तममारुह्य देवासुरमहाहवे योद्धुकामं महावीर्यं वन्देऽहं गणनायकं यक्षकिन्नरगन्धर्व सिद्धविद्याधरे सदा स्तूयमानं महात्मानं वन्देऽहं गणनायकं सर्वविघ्नकरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकं गणाष्टकमिदं पुण्यं भक्तितो यः पठेन्नरः विमुक्तः सर्वपापेभ्यो रुद्रलोकं स गच्छति। एकदन्तं महाकायं तप्तकाञ्चनसन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकं मौञ्जीकृष्णाजिनधरं नागयज्ञोपवीतिनं बालेन्दुबिलसन्मौलिं वन्देऽहं गणनायकम् अम्बिकाहृदयानन्दं मातृभिः परिपालितं भक्तप्रियं मदोन्नमतं वन्देऽहं गणनायकं चित्ररत्नविचित्राङ्गं चित्रमालाविभूषितं चित्ररूपधरं देवं वन्देऽहं गणनायकं गजवक्त्रं सुरश्रेष्ठं कर्णचामरभूषितं पाशाङ्कुशधरं देवं वन्देऽहं गणनायकं मूषिकोत्तममारुह्य देवासुरमहाहवे योद्धुकामं महावीर्यं वन्देऽहं गणनायकं यक्षकिन्नरगन्धर्व सिद्धविद्याधरे सदा स्तूयमानं महात्मानं वन्देऽहं गणनायकं सर्वविघ्नकरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकं गणाष्टकमिदं पुण्यं भक्तितो यः पठेन्नरः विमुक्तः सर्वपापेभ्यो रुद्रलोकं स गच्छति। एकदन्तं महाकायं तप्तकाञ्चनसन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकं
मौञ्जी कृष्णाजिनधरं नागयज्ञोपवीतिनं बालेन्दुबिलसन्मौलिं वन्देऽहं गणनायकम् अम्बिकाहृदयानन्दं मातृभिः परिपालितं भक्तप्रियं मदोन्नमतं वन्देऽहं गणनायकं चित्ररत्नविचित्राङ्गं चित्रमालाविभूषितं चित्ररूपधरं देवं वन्देऽहं गणनायकम् गजवक्त्रं सुरश्रेष्ठं कर्णचामरभूषितं पाशाङ्कुशधरं देवं वन्देऽहं गणनायकं मूषिकोत्तममारुह्य देवासुरमहाहवे योद्धुकामं महावीर्यं वन्देऽहं गणनायकम् यक्षकिन्नरगन्धर्व सिद्धविद्याधरे सदा स्तूयमानं महात्मानं वन्देऽहं गणनायकं सर्वविघ्नकरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकम् गणाष्टकमिदं पुण्यं भक्तितो यः पठेन्नरः विमुक्तः सर्वपापेभ्यो रुद्रलोकं स गच्छति। एकदन्तं महाकायं तप्तकाञ्चनसन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम् मौञ्जी कृष्णाजिनधरं नागयज्ञोपवीतिनं बालेन्दुबिलसन्मौलिं वन्देऽहं गणनायकम् अम्बिकाहृदयानन्दं मातृभिः परिपालितं भक्तप्रियं मदोन्नमतं वन्देऽहं गणनायकम् चित्ररत्नविचित्राङ्गं चित्रमालाविभूषितं चित्ररूपधरं देवं वन्देऽहं गणनायकम् गजवक्त्रं सुरश्रेष्ठं कर्णचामरभूषितं पाशाङ्कुशधरं देवं वन्देऽहं गणनायकम् मूषिकोत्तममारुह्य देवासुरमहाहवे योद्धुकामं महावीर्यं वन्देऽहं गणनायकम् यक्षकिन्नरगन्धर्व सिद्धविद्याधरे सदा स्तूयमानं महात्मानं वन्देऽहं गणनायकम् सर्वविघ्नकरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकम् गणाष्टकमिदं पुण्यं भक्तितो यः पठेन्नरः विमुक्तः सर्वपापेभ्यो रुद्रलोकं स गच्छति। एकदन्तं महाकायं तप्तकाञ्चनसन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम् मौञ्जी कृष्णाजिनधरं नागयज्ञोपवीतिनं बालेन्दुबिलसन्मौलिं वन्देऽहं गणनायकम् अम्बिकाहृदयानन्दं मातृभिः परिपालितं भक्तप्रियं मदोन्नमतं वन्देऽहं गणनायकम् चित्ररत्नविचित्राङ्गं चित्रमालाविभूषितं चित्ररूपधरं देवं वन्देऽहं गणनायकम् गजवक्त्रं सुरश्रेष्ठं कर्णचामरभूषितं
पाशाङ्कुशधरं देवं वन्देऽहं गणनायकम् मूषिकोत्तममारुह्य देवासुरमहाहवे योद्धुकामं महावीर्यं वन्देऽहं गणनायकम् यक्षकिन्नरगन्धर्वा सिद्धविद्याधरे सदा स्तूयमानं महात्मानं वन्देऽहं गणनायकम् सर्वविघ्नकरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकम् गणाष्टकमिदं पुण्यं भक्तितो यः पठेन्नरः विमुक्तः सर्वपापेभ्यो रुद्रलोकं स गच्छति। एकदन्तं महाकायं तप्तकाञ्चनसन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम् मौञ्जीकृष्णाजिनधरं नागयज्ञोपवीतिनं बालेन्दुबिलसन्मौलिं वन्देऽहं गणनायकम् अम्बिकाहृदयानन्दं मातृभिः परिपालितं भक्तप्रियं मदोन्नमतं वन्देऽहं गणनायकम् चित्ररत्नविचित्राङ्गं चित्रमालाविभूषितं चित्ररूपधरं देवं वन्देऽहं गणनायकम् गजवक्त्रं सुरश्रेष्ठं कर्णचामरभूषितं पाशाङ्कुशधरं देवं वन्देऽहं गणनायकम् मूषिकोत्तममारुह्य देवासुरमहाहवे योद्धुकामं महावीर्यं वन्देऽहं गणनायकम् यक्षकिन्नरगन्धर्वा सिद्धविद्याधरे सदा स्तूयमानं महात्मानं वन्देऽहं गणनायकम् सर्वविघ्नकरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकम् गणाष्टकमिदं पुण्यं भक्तितो यः पठेन्नरः विमुक्तः सर्वपापेभ्यो रुद्रलोकं स गच्छति।